येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवमस्ति। चर्मणो अन्यति सूत्रं वयं ह्यः कृतवन्तः न? चर्मणो अन्यति सूत्रं कृतवन्तः। तदनन्तरं पुनः अग्रिमं सूत्रमस्ति तदस्य तदस्मिन् स्यादिति। तदस्य तदस्मिन् स्यात् इति तत्र अग्रिमं सूत्रं। तत्र एवमस्ति तदस्य तत् अस्य तत् अस्मिन् स्यात्। अरे एषा वैदेही कुत्र गतवती आसीत् एतावत्पर्यन्तं? बहु दिनानि जातानि, भवती न दृश्यते। मध्ये आगच्छतु। तत्र अस्तु, तत् अस्य तत् अस्मिन् स्यात् इति तत्र पदच्छेदः कथितः भवति। एकनिमेषः, कार्याणि करोमि लैपटॉप मध्ये इति कृत्वा पश्यतु। तत्र तदर्थं तत्र एवमस्ति, प्रकृति विकृति भावः भवति खलु अत्र। तत् समाप्तम्। आम्, तदर्थं तदस्य तदस्मिन् स्यात् इति तदर्थं विकृतेः प्रकृतौ इति तत्र सम्पन्नं तदभवत् इदानीं। तदनन्तरं पुनः इति कय्यड तदस्य स्यादिति तदस्मिन् स्यादिति च अर्थे प्रथमान्तात् यथा विहितं प्रत्ययः स्यात् इत्यर्थः। अर्थः स्पष्टः। तत्र किं भवति? तत्र स्पष्टमस्ति किं तदस्य स्यात्, तदस्य स्यात् इत्यर्थे अथवा तदस्मिन् स्यात् इत्यर्थे च प्रथमान्तात् यथा विहितं प्रत्ययः स्यात् इत्यर्थः। स्यात् इत्यस्य स्यात् इत्यत्र संभावने अलम् इति संभावने लिङ्, अर्थात् संभावनार्थे लिङ् प्रत्ययः अस्ति। तत्र लिङ् लकारः अस्ति। संभावने अर्थे एवं स्यात्, एवं संभावना अस्ति। एकया दृष्ट्या उत्प्रेक्ष्यते। संभावना इत्युक्ते उत्प्रेक्ष्यते। संभावने अलम् इति संभावने लिङ्।
तत्र एवमस्ति उदाहरणं किमस्ति तत्र प्राकार आसाम् इष्टकानां स्यादिति प्राकारीयाः इष्टकाः प्राकारः आसाम् इष्टकानां स्यात् इति प्राकारनिर्माणार्थम् एताः इष्टकाः योग्याः स्यात् इति प्राकारीयाः इष्टकाः इति षष्ट्यर्थस्य उदाहरणम् प्राकारनिर्माणं प्राकारीयाः इष्टकाः प्राकारः आसाम् इष्टकानां स्यात् अर्थात् एताभिः इष्टकाभिः प्राकारस्य निर्माणं कर्तुं शक्यते स्यात् संभावना अस्ति इत्यर्थे किं भवति प्राकारीयाः इष्टकाः इति प्रयोगः प्राकारीयाः प्राकारशब्दात् कः प्रत्ययः भवति छ प्रत्ययः भवति औत्सर्गिकः छ प्रत्ययः औत्सर्गिके छ प्रत्यये प्राकार छ ईय प्राकारीय इति शब्दः भवति प्रासाद निर्माणार्थं स्याद् इति दारु काष्ठं प्रासादीयं दारु इत्युक्ते प्रासादः अस्य स्यात् इति लकड़ी प्रासादीयं दारु एतदपि किमस्ति षष्ठी उदाहरणमस्ति प्रासादः अस्य स्यात् इति प्रासादीयं प्राकारः अस्य स्यात् इति प्राकारीय सप्तम्याः उदाहरणमस्ति प्राकारो अस्मिन् स्यात् इति प्राकारीयः देशः प्राकारः अस्मिन् स्यात् इति प्राकारीयः सर्वत्र छ प्रत्ययः कश्चन देशः तर्हि अत्र भवननिर्माणं कर्तुं शक्यते इति अत्र किमस्ति कस्मिन् अर्थे प्राकारः अस्मिन् स्यात् प्राकारीयो देशः इति सूत्रे अस्ति इति शब्दः अस्ति सूत्रे इति शब्दः किमर्थं दत्तः इत्युक्ते इति शब्दः लौकिकीं विवक्षाम् अनुसारयति तत्र इति शब्दस्य एवम् अर्थः सर्वसाधारण वस्तु भवति अर्थात् कामन् इति भवति तत्रैव एतस्य प्रयोगः भवति वैयक्तिक सन्दर्भेषु अयं प्रयोगः न भवति इति लौकिकीं विवक्षा इत्युक्ते सर्वसाधारणीं विवक्षां यदा कामन् सामान्यं यदा प्रासादः देवदत्तस्य स्यात् तद् विशिष्टं जातं तद् विशेषः जातः देवदत्तः कश्चन व्यक्तिविशेषः तत्र किं नास्ति लौकिकत्वं नास्ति सार्वसाधारणत्वं नास्ति तत्र अयं नियमः नास्ति प्रासादः देवदत्तस्य स्यात् इत्यर्थे प्रयोगः न भवति तेन इह न तर्हि इति शब्दः लौकिकी विवक्षाम् अनुसारयति एवमस्ति इति शब्दः शिष्टत्वव्यवहारम् इत्यर्थः अभवत् तत्पर्याप्तं परिखायाः ठञ् अन्तिम सूत्रम् एतस्मिन् प्रकरणे परिखायाः ठञ् इति सूत्रं परिखा इति भवन्तः जानन्ति परिखा इत्युक्ते यदा राजभवनं भवति खलु राजभवनस्य चतुर्षु भागेषु खायि इति वदति खलु गर्तः भवति तत्र जनाः आगन्तुं न शक्नुवन्ति इति तत्र यदा शत्रवः आगन्तुं न शक्नुवन्ति इति परिखा निर्माणं करोति यदा भवन्तः जानन्ति रामायण इत्यादिषु सीरियल् तत्र प्रमाणं तत्र एवं एक द्वारं भवति तद् उद्घाटयति एवं ब्रिड्ज् भवति द्वारमेवम् उद्घाटयति चेत् ब्रिड्ज् इव आगच्छति बाहुबली इति चलनचित्रं स्मरतु तत्र अस्ति एतादृशं तर्हि सर्वत्र परिखा भवति आम् परिखा भवति चतुर्षु भागेषु सः गच्छति खलु एवं तत्र एकवृक्षस्य सहायं स्वीकृत्य गच्छति इति सर्वं दर्शयति
मम मम यदा बाहुबली इति चलनचित्रेण सह मम किञ्चित् आत्मीयः सम्बन्धः अस्ति। सः तस्य मलयाळभाषायां सर्वभाषासु तस्य एतत् किं भवति, सर्वासु भाषासु तस्य डब्बिङ्ग् अभवत्। तर्हि तत्र मलयाळभाषायामपि तस्य डब्बिङ्ग् अभवत्। तर्हि सः बाहुबली कृते ध्वनिं दत्तवान्, मम भ्राता दत्तवान् तस्य ध्वनि। सः मम एक ब्रदर् अस्ति, सः एतत् किं वदामः, मम स्वयं न किञ्चित् मम एव भ्राता अस्ति मम रिलेशन्। तर्हि सः आसीत् तत्र बाहुबली ध्वनिं दत्तवान् इति। अस्माकं गृहेषु सः बहु हीरो अभवत् किञ्चित् कालम्। अस्माकं परिवारे सर्वत्र बाहुबली इति। तर्हि तत् चलनचित्रं द्वितीयवारं दृष्टवान् तेन सह। परिखायाः ठञ् इति। बालकानां सर्वं सः हीरो अभवत्। किञ्चित् युवकः अस्ति, बालकानां सर्व हीरो अभवत् सः बाहुबली। परिखायाः ठञ्। अस्तु, तर्हि पारिखेयी भूमि, पारिखेयी भूमि इत्यर्थः। ठञ् प्रत्ययः भवति। परिखायाः कृते योग्या भूमि परिखायाः स्यात्। परिखा अस्याः अस्याम् अस्ति वा इत्यर्थे कर्तुं शक्यते। परिखा अस्याः अस्याम् अस्ति वा इत्यर्थे परिखा शब्दात् ठञ् प्रत्ययः भवति। तर्हि परिखा ठञ् प्रत्ययः भवति चेत् किं भवति, तत्र इ आदेशः भवति खलु। ए आदेशः भवति चेत् परिखेय इति भवति, पारिखेय इति भवति। पारिखेय शब्दात् पुनः तत्र किं भवति, ङित् अस्ति, ङीपु भवति। पारिखेयी इति स्त्रीलिङ्गे शब्दः इति। तद्धिते क्षयतोः पूर्णः अवधिः इति समाप्तं तत्। इदानीम् अग्रिमं प्रकरणम् आरभते। अत्र अस्ति अथ तद्धित आर्हीय प्रकरणम् इति अस्ति। तद्धित आर्हीय प्रकरणम् इति प्रकरणस्य नाम। तत्र अथ आर्हीयाः इति प्राग्वतेः तत्र तावत्पर्यन्तं भवति एतत्। तेन तुल्यं क्रिया चेत् वति इति सूत्रमस्ति अग्रे 1778 तावत्पर्यन्तं। तत्र प्राग्वतेष्ठञ् इति ठञ् भवति। इतः ठञ् भवति। 177 यदा भावकर्मार्थ प्रकरणम् इति भवति अग्रिमं प्रकरणम्। तत्र अग्रिमप्रकरणमस्ति तद्धितेषु भावकर्मार्थाः इति प्रकरणमस्ति। तत्र तुल्यं क्रिया चेत् वतिः इति प्रथमं सूत्रं। ब्राह्मणेन तुल्यं ब्राह्मणवत् इत्यादि उदाहरणं। पुत्रेण तुल्यः पुत्रतुल्यः इत्यादि, पुत्रवत् इत्यादि प्रयोगः भवति। तत्र तेन तुल्यं क्रिया चेत् वति। तावत्पर्यन्तं प्राक् इति वतेः प्राक् पर्यन्तं किं भवति, वतेः प्राक् पर्यन्तं किं ठञ् अधिकारः भवति। ठञ् अधिक्रियते। तावत्पर्यन्तं ठञ् प्रत्ययस्य अधिकारः भवति। तर्हि तद् सूत्रं भवति 51115 अस्ति 51114 आकलिकडाद्यन्तवचने इति सूत्रं भवति। आकलिकडाद्यन्तवचने इति, आकलिकट् आद्यन्तवचने इति, आकलिकाड्यन्तवचने इति तावत्पर्यन्तं तद् 51114 पर्यन्तं। 51114 बहु दीर्घम् अस्ति एतत्। अर्थात् 90 उपशत सूत्राणि अस्मिन् अधिकारे अस्ति। ठञ् अधिकारः भवति। ततः प्राक् ठञ् अधिक्रियते इति। अर्थात् अत्र औत्सर्गिकः ठञ् भवति सर्वत्र। यत्र यत्र अन्य अपवादप्रत्ययाः न सन्ति तत्र सर्वत्र किं भवति, ठञ् प्रत्ययः भवति, अन्यथा अपवादप्रत्ययाः भवन्ति। तर्हि प्राग्वतेः ठञ् इति पदच्छेदः। प्राग्वतेः ठञ्
वति इति तत्र उपलक्षणं तेन तुल्यं वति इति तेन तुल्यं क्रिया चेत् वति इति तेन तुल्यं क्रिया चेत् वति इति वतिं वक्ष्यति ततः प्राक् तावत् ततः प्राक् पर्यन्तं किमस्ति ठञ् अधिक्रियते ठञ् प्रत्ययः अधिक्रियते इत्यर्थः ठञ् प्रत्ययः अधिक्रियते इत्यर्थः अधिक्रियते इत्यर्थः अग्रे गच्छामः आर्हाद् अगोपुच्छ संख्या परिमाणात् ठक् इति सूत्रम् आर्हाद् अगोपुच्छ संख्या परिमाणात् ठक् इति अग्रिमं सूत्रम् आ अर्हात् अगोपुच्छ संख्या परिमाणात् ठक् इति पदच्छेदः आ अर्हाद् इति पदच्छेदः करणीयः तत्र अर्ह शब्दस्य अर्हति इति तत्र सूत्रमस्ति तस्य तदर्हति इति सूत्रगते अर्हति शब्दे एकदेशानुकरणम् अर्हेति अर्ह शब्दः अत्र अस्ति तद् अर्ह तदर्हति इति सूत्रमस्ति तदर्हति इति 5163 तावत् पर्यन्तम् इत्यर्थः तदर्हति इति सूत्रपर्यन्तं ये अर्थाः कथिताः सन्ति तो तावत् पर्यन्तं किं भवति सामान्यतः ठक् प्रत्ययस्य अधिकारः स्यात् इति तत्र अन्तर्गत अधिकारः ठक् अधिकारः अत्र पूर्णतः ठञ् अधिकारः अस्ति तन्मध्ये इदानीं किञ्चित् विशिष्टं वदति तदर्हति इति सूत्रं तदर्हति इति सूत्रं 5163 अस्ति तावत् पर्यन्तं 5163 तावत् पर्यन्तं किं भवति ठक् अधिकारः भवति तदेव आ अर्हात् अभिव्यापी अस्ति तावत् तदपि स्वीकृत्य अर्थात् तत्र एकस्य अधिकारस्य अन्तः अपरस्य अधिकारस्य तत्र अपरस्य अधिकारस्य समावेशनं कृतमस्ति अत्र वस्तुतः ठञ् अधिकारः चलति ठञ् अधिकारस्य अन्तः इदानीं ठक् अधिकारः क्रियते कुसुमे कुसुमोत्पत्ति इव किं कुसुमे कुसुमोत्पत्ति श्रूयते न खलु दृश्यते इति अस्ति एतदेक प्रहेलिका अस्ति जानाति खलु प्रहेलिका कुसुमे कुसुमोत्पत्ति श्रूयते न खलु बाले तव मुखाम्बोजे दृष्टम् इन्दीवरद्वयम् इति तस्य समस्या पूर्तिः एवं वदति कुसुमे कुसुमोत्पत्तिः इति कुसुमे कुसुमोत्पत्तिः तु न भवति कुसुमं तु कुसुममेव भवति पुष्पे पुष्पोत्पत्तिः कुतः भवति केवलं श्रूयते न खलु दृश्यते इति तर्हि तस्य कालिदासस्य तस्य समस्यायाः पूरणं बाले तव मुखाम्बोजे दृष्टम् इन्दीवरद्वयम् इति मुखम् इति अम्बोजः कमलं तत्र नेत्रे इन्दीवरद्वयम् इति तर्हि मुखरूप कमले मुखरूप पुष्पे नेत्ररूप पुष्पस्य उत्पत्तिः इति कालिदासः तत्र बाले तव मुखाम्बोजे दृष्टम् इन्दीवरद्वयम् इति एका समस्या अस्ति तथा अस्तु तत्र अत्रापि एवम् अस्ति ठञ् पुनः अन्तः ठक् अधिकारः तद् कियत् पर्यन्तं चलेत् तदर्हति इति सूत्रपर्यन्तं चलेत् 1728 पर्यन्तम् इत्येतद् अभिव्याप्य तदेव आ इति वयं विशेषतया पदच्छेदं कृतवन्तः अभिव्याप्ति अस्ति आ इत्यस्य आ अभिव्याप्त्यर्थे अस्ति तदर्हति अपि इन्क्लूड् अस्ति तत्र तदर्हति इत्यपि स्वीकृत्य तत्र तदर्हति इति पर्यन्तं क्लास तत्र तावत् पर्यन्तम् एतद् भवति इत्येतद् अभिव्याप्य ठक् अधिकारमध्ये किं भवति
ठञः अपवादः ठक् अधिक्रियते ठञः अपवादरूपेण ठक् अधिक्रियते परन्तु तत्र केषाञ्चन शब्दानां एतत् न भवति तत्रापि उक्तं तत्र के शब्दाः सन्ति कान् शब्दान् त्यक्त्वा एतेषां शब्दानां तत्र एतत् करणीयं भवति ततः गुरुक्तः निष्कासः भवति के शब्दाः भवन्ति तत्र अगोपुच्छ इति अस्ति खलु गोपुच्छ संख्या परिमाण गोपुच्छ शब्दः तदनन्तरं पुनः के शब्दाः एकं तु गोपुच्छ शब्दः अपरं तु संख्यावाचक शब्दाः अपरं तु परिमाणवाची शब्दाः एतेभ्यः गोपुच्छ संख्या परिमाणवाचकेभ्यः शब्देभ्यः तान् त्यक्त्वा अन्यत्र अन्य सर्वेषु शब्देषु किं भवति तावत्पर्यन्तं ठञः अपवादरूपेण ठकः अधिकारः भवति ठक् अधिकारः भवति ठक् प्रत्ययः भवति इत्यर्थः अग्रे तदेव तत्र सूत्रे इदानीं वयं किञ्चित् वयं सूत्रार्थं दृष्टवन्तः किञ्चित् वयं मनोरमां पश्यामः मनोरमायामस्ति तदर्हति सूत्रगते अर्हति शब्दे एकदेशानुकरणम् अर्हेति तच्च तद्घटित सूत्रपरम् आङ् अभिव्याप्तौ व्याख्यानात् आङ् अभिव्याप्तौ व्याख्यानात् तदाह तदर्हति तत्र संख्या अनन्तरं परिमाण शब्दः पृथक् ग्रहणं कृतमस्ति संख्या परिमाणयोः तत्र पृथक् ग्रहणम् अस्ति पृथक् ग्रहणेन किं ज्ञातव्यं संख्या भिन्ना अस्ति तत्र भिन्नं भिन्नम् अस्ति तत्र संख्या का अस्ति परिमाणः कः अस्ति इति विषयेपि किञ्चित् अत्र मनोरमायाम् उक्तमस्ति अन्यथा वयं संख्या परिमाणं समानमिति न चिन्तनीयं संख्या भिन्ना अस्ति परिमाणः भिन्नः अस्ति पृथग्ग्रहणात् संख्या न परिमाणम् इति ज्ञातव्यं भाष्ये एतयोः द्वयोः अपि विवरणमपि दत्तमस्ति ऊर्ध्वमानं किलोन्मानं परिमाणं तु सर्वतः आयामस्तु प्रमाणं स्यात् संख्या बाह्या तु सर्वतः इति तत्र संख्या परिमाणयोः भेदं दर्शयति कथमस्ति तत्र परिमाणाः त्रिविधाः तत्र किमस्ति उन्मानम् आयामः तत्र त्रिधा अस्ति किमस्ति एकं तु किमस्ति उन्मानम् अपरं तु आयामः परिमाणं तृतीयं तु आयामः इति त्रिधा तत्र परिमाणः अस्ति उन्मानं परिमाणम् आयामः इति परिमाणस्य त्रिप्रकारक परिमाणाः भवन्ति तदेव ऊर्ध्वमानं परिमाणः एकम् ऊर्ध्वमानं किल उन्मानम् अर्थात् ऊर्ध्वगाम अर्थात् तस्य यदा कस्यचित् एतत् सर्वं पश्यति किं तुलायाम् आरोप्य द्रव्यगुरुत्वं येन परिच्छिद्यते तद् उन्मानम् तुला भवति खलु किं भवति तद् उन्मानं नाम तराजु किं वदति आमां तदुन्मानं यत्र तदेव तुलायाम् आरोप्य द्रव्यगुरुत्वं येन परिच्छिद्यते तदुन्मानं तत्र गुञ्जा माष निष्क सुवर्ण पलादि एतत् सर्वं पुरातनकालस्य परिमाणवाचकशब्दाः गुञ्जा माषः यदा सुवर्णादिकं भवति तद् गुञ्जा माषः इत्यादिकम् एकमाषः स्थापयति तावत् तुल्यं सुवर्णं तर्हि तद् परिमाण एक उन्मानस्य एकैक प्रकारः गुञ्जा माषः निष्क सुवर्ण पलादि एतत् सर्वम् एकैक पुरातनकालस्य परिमाणम् अनन्तरं
यदा भवन्तः वदन्ति गृहेषु इदानीं भवन्तः वदन्ति पाय्लि पाय्लि इति वदति खलु पाय्लि पाय्लि वा यदा भवन्तः गृहे भवति खलु यदा तादृशं परिमाणं परिचित्यते द्रोणो व्रीहिः इत्यादिकं तत्सर्वं परिमाणं येन काष्ठनिर्मितेन आयतविस्तृतोच्छ्रितेन पात्रविशेषेण पात्रगत आयाम विस्तारो उच्छ्रायैः व्रीह्यादि परिचित्यते तत्परिमाणं प्रास्थादिकं प्रास्थः द्रोणः इत्यादि आधुनिके काले